विजय दिवसस्य 50 वर्षपूर्त्यवसरे सम्पूर्णेऽपि देशे वीरभटानां शौर्यं बलिदानं च स्मर्यते। राष्ट्रपतिः रामनाथ कोविन्दः अद्य बांग्लादेशस्य स्वतन्त्रतायाः स्वर्णजयन्ती समारोहे मुख्यातिथिरूपे भागं ग्रहीष्यति। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी राष्ट्रिय समर स्मारक स्थले हुतिंगतेभ्यः वीरभटेभ्यः श्रद्धाञ्जलिं प्रदास्यति। प्रधानमन्त्री नरेन्द्र मोदी गुजरातस्य आणन्द इति स्थले समायोजितस्य प्राकृतिक कृषिः इति विषयाधारितस्य राष्ट्रिय सम्मेलनस्य समापनसत्रे भागं ग्रहीष्यति। दृश्यश्रव्यपरान्तर्जालीय माध्यमेन एतस्मिन् कार्यक्रमे श्रीमोदी कृषकान् सम्बोधयिष्यति। राज्यसभायाम् अद्य कोविड-19 संक्रमणस्य नूतनस्वरूपस्य ओमिक्रॉन इत्येतस्य प्रकरणैः उत्पन्नासु स्थितिषु चर्चा भविष्यति। तत्रैव लोकसभायां केन्द्रीयः पर्यावरणमन्त्री भूपेन्द्र यादवः अद्य जैविक विविधता संशोधन विधेयकं 2021 इत्येतत् प्रस्तोष्यति। विश्व बैडमिंटन चैंपियनशिप प्रतिस्पर्धायाम् अद्य भारतीय क्रीडकानाम् उपनिर्णायक स्पर्धाः महिलैकल वर्गे पीवी सिन्धु थाईलैंड देशीयां पोर्णपावी चोचुवोंगं विरुध्य क्रीडिष्यति। तत्रैव पुरुष एकल वर्गे किदाम्बी श्रीकान्तस्य एचएस प्रणोयस्य लक्ष्य सेनस्य च भविष्यन्ति स्पर्धाः। अर्जेंटीनायाः बार्सिलोनायाश्च प्रख्यातः क्रीडकः सर्जियो एग्युरोः पादकन्दुकक्रीडा प्रारूपात् संन्यासं गृहीतवान्। स्वास्थ्यकारणैः तेन एषः निर्णयः गृहीतः। अभिवादये, हमस्मि हेमलता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अथ वार्ताः विस्तरेण। अशेषे हि देशे अद्य विजयदिवसः पूर्णोत्साहेन आमान्यते। विजयदिवसस्य 50 वर्षपूर्त्यवसरे नैके कार्यक्रमाः समायोजयिष्यते। विजयदिवसस्य एतत् दिनं देशस्य वीरभटानां वीरतां, शौर्यम्, अदम्यसाहसं, बलिदानं च प्रख्यापति। एतस्मिन् दिने 1971 वर्षे भारतेन पाकिस्तानं पराजितम् आसीत्। एतदनन्तरं पूर्वी पाकिस्तानः स्वतन्त्रः अभूत्, यच्च सम्प्रति बांग्लादेश नाम्ना ज्ञायते। एतस्मिन् संग्रामे 93,000 पाकिस्तानदेशीयः सैनिकाः आत्मसमर्पणं कृतवन्तः, येन भारतीय वीरभटानां वीरता, शौर्यश्च सरलतया ज्ञातुं शक्यते। राष्ट्रपतिः रामनाथ कोविन्दः 1970 बांग्लादेशस्य मुक्तिसंग्रामे हुतिंगतेभ्यः भारतीय नागरिकेभ्यः बांग्लादेशी नागरिकेभ्यश्च श्रद्धाञ्जलिं प्रदातुं बांग्लादेशस्य राष्ट्रिय शहीद स्मारक इति स्थानं सम्प्राप्तवान्। श्रीकोविन्दः हुतिंगतेभ्यः वीरभटेभ्यः पुष्पाञ्जलिः समर्प्य अशोकवृक्षम् आरोपितवान्। ध्यातव्यं यत् राष्ट्रपतिः कोविन्दः बांग्लादेशस्य 50तमे विजयदिवससमारोहे भागं भजितुं 3-दिवसीय यात्रायां ढाकां सम्प्राप्तवान्। एषः विजयदिवससमारोहः अद्य समायोजयिष्यते। यात्रायाः प्रथमे दिवसे राष्ट्रपतिः प्रधानमन्त्रिणा शेख हसीनया सह मेलनं कृतवान्। सममेव श्रीकोविन्दः विदेशमन्त्रिणा ए.के. अब्दुल्ल मोमिनेन चापि वार्तां कृतवान्। भारतीय राष्ट्रपति बांग्लादेशी प्रधानमन्त्रिणो च मध्ये प्रायशः 20 निमेषं यावत् चर्चा सञ्जाता। वार्तान्तर्गतं नैकेषु द्विपक्षीय प्रकरणेषु विचारविमर्शो अभूत्। भारत-बांग्लादेशयोः मध्ये द्विपक्षीय प्रतिनिधिमण्डलस्तरस्य उपवेशनं बांग्लादेशस्य राष्ट्रपतेः आधिकारिक आवासे बंगभवने सञ्जातम्। उपवेशने राष्ट्रपतिः रामनाथ कोविन्दः, विदेशसचिवः हर्षवर्धन श्रृंगलाः, भारतीय उच्चायुक्तः विक्रमः दोरास्वामी, अन्ये प्रतिनिधयः च उपस्थिताः आसन्। एतदन्तर्गतम् उभयोः देशयोः मध्ये द्विपक्षीय प्रकरणेषु मन्त्रणा अभूत्।
प्रधानमंत्री नरेंद्र मोदी गुजरातस्य आणंद इति स्थले समायोजितस्य प्राकृतिक कृषि इति विषयाधारितस्य राष्ट्रीय सम्मेलनस्य समापनसत्रे भागं ग्रहीष्यति। कार्यक्रमः एषः दृश्यश्रव्यपरान्तर्जालीय माध्यमेन समायोजयिष्यति। एतस्मिन् कार्यक्रमे श्रीमोदी कृषकान् सम्बोधयिष्यति। विगतेषु दिनेषु उत्तरप्रदेशस्य बलरामपुर जनपदे सरयू परियोजनायाः लोकार्पणं कार्यक्रमे प्रधानमन्त्री श्री मोदी एतस्य प्राकृतिक कृष्याधारितस्य कार्यक्रमस्य कृते कृषकान् आमन्त्रितवान् आसीत्। संसदः शीतकालीनसत्रे अद्य नैकेषु विधेयकेषु चर्चा भविष्यति। लोकसभायां केन्द्रीयः पर्यावरणमन्त्री भूपेन्द्र यादवः अद्य जैविक विविधता संशोधन विधेयकं 2021 इत्येतत् प्रस्तोष्यति। राज्यसभायाम् अद्य कोविड-19 संक्रमणस्य नूतन स्वरूपस्य ओमिक्रॉन इत्येतस्य प्रकरणैः उत्पन्नासु स्थितिषु चर्चा भविष्यति। सममेव केन्द्रीयः वित्तमन्त्री निर्मला सीतारमणः स्वापक औषधि मनः प्रभावी पदार्थ संशोधनं विधेयक 2021 इत्येतत् प्रस्तोष्यति। केन्द्रीय मंत्रिमण्डलेन देशे सेमी कंडक्टर इति विद्युत्पकरणानाम् अर्धचालकस्य प्रदर्शन निर्माण सम्बद्धस्य पारिस्थितिक तन्त्रस्य च विकासाय कल्पितस्य कार्यक्रमस्य कृते स्वीकृतिः प्रदत्ता। गतदिने नवदिल्ल्यां वार्ताहरान् सम्बोधयन् सूचना प्रसारण मन्त्री अनुराग सिंह ठाकुरः विज्ञापितवान् यत् आगामिषु 6 वर्षेषु एतस्यै परियोजनायै 670 कोटि रूप्यकाणि व्ययीकरिष्यति। तेनोक्तं यत् अनया योजनया देशस्य आत्मनिर्भर भारत कार्यक्रमः अपि सुदृढ़ो भविष्यति। देश में रुपए डेबिट कार्ड और कम वैल्यू के भीम यूपीआई के द्वारा डिजिटल ट्रांजैक्शंस को बढ़ावा देने के लिए इंसेंटिव दिए जाने की इस योजना को मंजूरी दी गई। इसके ऊपर लगभग 1300 करोड़ रुपया खर्च आएगा। केन्द्रीय मंत्रिमण्डलेन 21-2000 वर्षतः 26-2000 वर्षं यावत् प्रवर्तयिष्यमाणायाः प्रधानमंत्री कृषि सिंचन योजनायाः कार्यान्वयनाय अपि स्वीकृतिः दत्ता। अनया योजनया 2.5 लाख संख्याकान् अनुसूचित जाति जनजातीयान् च कृषकान् समेत्य प्रायः 22 लक्षं कृषकाः समन्विताः भविष्यन्ति। संयुक्त राष्ट्र शैक्षिक वैज्ञानिक सांस्कृतिक संगठनेन यूनेस्को इत्यनेन मानवतायाः अमूर्त सांस्कृतिक निधेः प्रतिनिधि सूच्यां विश्व प्रसिद्धं कोलकातायाः दुर्गापूजनं समाविष्टुं समुद्घोषणा कृता। फ्रांसस्य पेरिसे समायोज्यमाणे अमूर्त सांस्कृतिक निधि सुरक्षायै अंतरशासकीय समितेः 16 सत्रे एतस्य निर्णयस्य समुद्घोषणा जाता। एतेन निर्णयेन दुर्गापूजन ख्यातिः अशेषे हि देशे प्रसारिता भविष्यति। प्रधानमंत्री नरेंद्र मोदी एतन्निर्णये प्रसन्नतां प्रकटयन् ट्वीट माध्यमेन प्रख्यापितवान् यत् प्रत्येकस्य भारतीयस्य कृते अतीव गौरवस्य हर्षस्य च विषयोऽयम्। दुर्गापूजनम् अस्माकं सर्वोत्तम परम्पराः लोकाचारान् च प्रकटयति। कोलकातायाः दुर्गापूजनम् एतादृशः अनुभवः यच्च प्रत्येकेन गृह्णीयते। विश्व स्वास्थ्य संघटनेन विज्ञापितं यत् प्रारंभिक संकेतैः एतत् ज्ञातं यत् कोरोना संक्रमणस्य ओमिक्रॉन इति नूतन स्वरूपं विरुध्य कोविड-19 प्रतिरोधी सूच्यौषधानि न तावत् प्रभाववत्वयुतानि। विश्व स्वास्थ्य संघटनेन स्वीय नूतन वक्तव्ये विज्ञापितं यत् सूच्यौषधानां प्रभावत्व ज्ञानाय अधिकानां प्रतिवेदनानाम् आवश्यकता अस्ति। विश्व स्वास्थ्य संघटनस्य अधिकारिभिः संसूचितं यत् ओमिक्रॉन संक्रमणम् अधिकतरं भीषणं भवितुं शक्यते। संघटनेन विज्ञापितं यत् एतस्य संक्रमणस्य व्याख्या अधिकतया सावधानतया भवेत् इति। बांग्लादेशे समायोज्यमाणायां पुरुषवर्गीय एशियन चैंपियंस हॉकी प्रतिस्पर्धायां भारतीय दलेन बांग्लादेशदलं 9-0 इत्यन्तरालेन पराजितम्।
बांग्लादेशं विरुध्य एतस्मिन् विजये भारतीयः दिलप्रीतः उत्कृष्टं प्रदर्शनं कृतवान्। भारतस्य अग्रिमा स्पर्धा 17 दिनाङ्के पाकिस्तानं विरुध्य भविता। एतस्यां स्पर्धायां प्रथमे चरणे भारतीयदलं 1-0 इत्यन्तरालेन अग्रेसत्वम् अभजत। द्वितीये चरणे भारतेन 2 गोलाङ्काः समर्जिताः। तृतीये चतुर्थे च चरणे भारतेन 3-3 गोलाङ्काः समर्जिताः। सम्पूर्णेऽपि द्वन्द्वे भारतीयदलेन पूर्णतया उत्कृष्टं प्रदर्शनं कृतम्। विश्व बैडमिंटन चैंपियनशिप प्रतिस्पर्धायाः पुरुषैकल वर्गे भारतीय बैडमिंटन क्रीडकस्य एच प्रणोयस्य उत्कृष्टं प्रदर्शनम् अनवरतं प्रवर्तते। प्रणोयः उत्कृष्ट प्रदर्शनेन निर्णायकात्मक चक्रं प्राविशत्। प्रणोयः मलेशिया देशीयं लिएउ डेरेनं 2:40 निमेषे 21-7, 21-17 इत्यन्तरालैः पराजितवान्। तत्रैव महिला युगलवर्गे अश्वनी पोनप्पा एन सिक्की रेड्डयोः युगलदलेन प्रतियोगितायाः अन्तिमे षोडशे स्थानं गृहीतम्। अर्जेंटीनायाः बार्सिलोनायाश्च प्रख्यातः क्रीडकः सर्जियो एग्युरोः पादकन्दुकक्रीडा प्रारूपात् संन्यासं गृहीतवान्। स्वास्थ्यकारणैः तेन एषः निर्णयः गृहीतः। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।